अभिषेक जलानुपाति मुग्ध अभिषेक जलानुपाति मुग्ध त्वदपाङ्गैः अवभूषिताङ्गवल्लीं त्वदपाङ्गैः अवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार मणिकुण्डलपीतचेलहार प्रमुखैस्ताम् अमरादयोन्वभूषन् प्रमुखैस्ताम् अमरादयोन्वभूषन्. Now again let us repeat line by line slowly. अभिषेक जलानुपाति मुग्ध अभिषेक जलानुपाति मुग्ध त्वदपाङ्गैः अवभूषिताङ्गवल्लीं त्वदपाङ्गैः अवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार मणिकुण्डलपीतचेलहार प्रमुखैस्ताम् अमरादयोन्वभूषन् प्रमुखैस्ताम् अमरादयोन्वभूषन्. Now let us sing the full sloka slowly. अभिषेक जलानुपाति मुग्ध त्वदपाङ्गैः अवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्ताम् अमरादयोन्वभूषन्. Now let us repeat the full sloka slowly. अभिषेक जलानुपाति मुग्ध त्वदपाङ्गैः अवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्ताम् अमरादयोन्वभूषन्. Now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? अभिषेक जलानुपाति मुग्ध त्वदपाङ्गैः अवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्ताम् अमरादयोन्वभूषन्. सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द. कृष्णा गुरुवायूरप्पा चरणम्.